त्रिपुरसुन्दरी स्तोत्रम् श्वेतपद्मासनारूढाम् शुद्धस्फटिका सन्निभा वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीम् शैलाधिराजतनया शङ्कर प्रियवल्लभा तरुणेन्दुनिभा वन्दे देवीं त्रिपुरसुन्दरीम् सर्वभूतमनोरम्या सर्वभूतेषु संस्थिता सर्वसम्पत्करी वन्दे देवीं त्रिपुरसुन्दरीम् पद्मालया पद्महस्ता पद्मसम्भवसेविता पद्मरागनिभा वन्दे देवी त्रिपुरसुन्दरी पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभाम् पञ्चब्रह्ममयी वन्दे देवी त्रिपुरसुन्दरी षट्पुण्डरीकनिलयां षडाननसुतामीमाम् षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरी हरार्धभागनियमामम्बामत्रिसुतां मृडाम् हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयी वन्दे देवीं त्रिपुरसुन्दरीम् नवमाणिक्यमकुटां नवनाथसुपूजिताम् नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीम् काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरेश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम् इति श्री त्रिपुरसुन्दरी स्तोत्रम् समपूर्णम्।